सोमतनोकृभ्यो द्वेषाभ्योऽन्यकृतेभ्य शिवरोधग्स्वाहा तुषानो अब्दुराज्यस्य वेद स्वाहायन्नो अग्निर्वरिवः कृणोत्वयम् वृथः पुरयेतु प्रभिन्दन् अयगुम् शत्रून् जयतु चर्षाणोऽयम् वाचम् जयतु वाजसातौ उर्विष्णो विक्रमस्वोरुक्षयायनः कृधि घृतम् घृतयोनेऽपि प्रप्रयज्ञपतिन्तिरा सोमोजिगादिगादिभिद्देवानामेति निष्कृतमृतस्य योनिमासदमजित्याः सदोऽस्य सद आसीदैषवो देवसवितः सोमस्तगुम् रक्षध्वम् मा वो दभते तत्त्वगुम् सोमदेवो देवानुपागायमहम् मनुष्यो मनुष्यान् सह प्रजया सह रायस्पोषेण नमो देवेभ्यः स्वधा पितृभ्य इदमहम् निर्वरुणस्य पाशात् सुवरभिविक्ष वैश्वानरम् ज्योतिरग्ने व्रतपदे त्वम् व्रतानाम् व्रतपतिरसिका मम तनोस्त्वय्यभूदियगम् सामयया तव तनोर्मय्यभूदेषा सा त्वयि यथा यथन्नो व्रतपदे व्रतिनो व्रतानि अत्यन्यानगान्नान्यानुपागामर्वा त्वा परेरविदम् परोपरे सन्तायुषेवैर्नवम् देवयज्ञायै देवस्तासवितामध्वानक्तोषधेत्रायस्मै नग्स्पथिते मैनगंहिगुंसेर्दिवमग्रे नमालेखीरन्तरिक्षम् मध्ये नमाहिगुंसे पृथिव्या सम्भव वनस्पते शतवलशो विलोह सहस्रवलशा विवयगुंहृहे यज्ञस्पथितस्ते निजान प्रणिनाय महते सौभगायाच्छिन्नो राजः सुवीरः पृथिव्यै त्वान्तरिक्षाय त्वा दिवे त्वा सुन्धताम् लोकः पितृषदनो यवोऽसि यवयास्मद्वेषो यवया राजे पितृणागिम् सदनमधि स्वावेशोऽस्यग्रे काले तृणाम् वनस्पतिरधित्वा स्थास्य नितस्य वित्ताद्देवस्त्वा सविता मध्वानक्तु सवित्फलाभ्यस्तौरथेभ्य बुद्धिमग्रस्तभानान्तरिक्षम् वृणपृथिवीमुपरेण हते धामान्यस्मसि मध्ये गावो यत्र भूरिशृङ्गा अयासः अत्राहतदुर्गायस्य विष्णोः परमम् पदमवभाति भूरेः विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य यज्ञः सखा तद्विष्णोः परमम् पदगम् सदा पश्यन्ति सूरयः दिवेव चक्षुराततम् ब्रह्मवनिम् क्षत्रवनिगुम् सुप्रजावनिगुम् रायस्पोषवनिम् पर्यूहामि ब्रह्मजगुंह क्षत्रम् प्रजाम् त्रिगुंह रायस्पोषम् त्रिगुंह परिवेरधिपरित्वा दैवेर्विशोऽयन्ताम् परिमगुम् रायस्पोषो यजमानम् मनुष्यान्तरिक्षस्य त्वासानामवगूहामि त्वमवीरस्युपो देवान् देवेर्विषः प्रागुर्वह्निरुषितो बृहस्पते धारयावसो निहव्याते स्वदन्तान् देवत्वष्टर्वसुरन्वरेवतीरमध्वमग्नेर्जनित्रमसि वृषणौ स्थपूर्वस्यायुरसि पुरोरवाधृतेनात्ते वृषणन्दधासाङ्गायत्रम् छन्दान प्रजायस्वत्रैष्टुभम् जागतम् छन्दान प्रजायस्व भवतन्नः समनसौ समोकसावरेपसौ मा यज्ञकम् यगम् दृष्टम् मा यज्ञपतिम् जातवेदतो शिवो भवतमद्यनः अग्नावग्निश्चरति प्रविष्टर्हीणाम् पुत्रो अधिराजगेशः स्वाहाकृत्य ब्रह्मणा तेजुहो विमा देवानाम् विषया गर्भागधेयम् आदुरस्य त्वा देवः विश्वासेनारभे सरिषामानुषानभ्यस्तौषधेभ्यः प्रोक्षाम्यपाम् पेरुरसि स्वात्तम् चित्सदेवगुम् हव्यमापो देवीश्वरतैनगुम् सन्ते प्राणो वायुना गच्छतागुम् संयजत्रेरङ्गानि संयज्ञपतिराशिराधृतेनात्तौ पशुन्द्रायेथागुम् रेवतीर्यज्ञपतिम् प्रियथा विशतो वातो अन्तरिक्षसजोर्देवेन वातेनास्य हविषस्मनाय च समस्य तनुवा भववर्षीयो वर्षीयसि यज्ञे यज्ञपतिन्धाः पृथिव्याः संवृतः पाहि नमस्त आदानार्वा प्रेहि घृतस्य कुल्यामनुसः प्रजया सह रायस्कोषेणापो देवीः शुद्धा इव शुद्धा यूयम् देवागुम् शुद्धा वयम् परिविष्टाः परिवेष्टारो वो भूयास्मा वाक्ताप्यायताम् प्राणस्ताप्यायताम् चक्षुस्ताप्यायताभिश्रोत्रम् दाप्यायताम् यादे प्राणान् शुज्जगामया चक्षुर्या श्रोत्रम् यत्ते क्रूरम् यदास्थितम् तत्ताप्यायताम् तत्त एतेन शुन्धतान्नाभिस्ताप्यायताम् वायुस्ताप्यायतागुम् शुद्धाश्चरित्राः समभ्यस्तमोषधेभ्यः पृथिव्यैनमोषधेत्रायस्वैनग्स्वधिते मैनगम् हिगम् रक्षसम् भावोऽसीतमहगम् रक्षोधमन्तमो नयामि योऽस्मान् देष्टियम् च वयम् विष्म इदमे नमसमन्तमो नयामीषे त्वा हृदेन द्या वा पृथिवी प्रोन्वाथामच्छिन्नो राजः सुवीरकुर्वन्धक्षमन्विहिवायो वीहिस्तोकानागस्वाहोर्ध्वनभसम् मारुतम् गच्छतम् सन्ते मनसा मनस्सम् प्राणेन प्राणो जुष्टम् देवेभ्यो हव्यम् घृतवत्सा ऐन्द्रः प्राणो अङ्गे अङ्गे निदेध्यैन्द्रो बालो अङ्गे अङ्गे विवो भुवद्देवत्वष्टर्भूरिदेशकम् समेतुषुरूपायक्षलक्ष्माणो भवथ देवत्रायन्तमवसेदकायो नत्वा माता पितरो मदन्तु श्रीरस्यग्नित्वा श्रीनात्वा वस्रवरिनन्वादस्य त्वाभ्यद्ये पोष्णोरगृह्या अपामोषधीरागुम् रोगिष्ये घृतम् घृतपावानः पिबतवसाम् वसापावानः पिबतान्तरिक्षस्य हविरसि स्वाहा त्वान्तरिक्षाय दिशः प्रदिश आदिशो विदिश उद्दिश स्वाहा दिभ्यो नमो दिभ्यः समुद्रम् गच्छ स्वाहान्तरिक्षम् गच्छ स्वाहा देवगुम् सवितारम् गच्छ स्वाहा होरात्रे गच्छ स्वाहा मित्रावरुणो गच्छ स्वाहा सोमम् गच्छ स्वाहा यज्ञम् गच्छ स्वाहा छन्दागुंसि गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा नभो दिव्यम् गच्छ स्वाहाग्निम् वैश्वानरम् गच्छ स्वाहाभ्यस्तौषधेभ्यो मनो मेह यच्छतनोऽन्वजम् पुत्रम् नप्तारमशीय सुगहितमभिशोचयोऽस्मान् द्वेष्टियम् च वयम् दुष्मो धाम्नो राजन्वितो वर्णनो मुञ्चयलाभो अग्निया वरुणे विषवामहे ततो वरुणनो मुञ्च हविष्मतीरिमा आपो हविष्मान् देवो अध्वरो हविष्मागुम् आविवासति हविष्मागुम् अस्तु सूर्यः अग्नेर्वोपन्नगृहस्य सदसि साधयामि सुम्नाय सुम्निने सुम्ने माधत्तेन्द्राग्नियोर्भागधेयेस्थमित्रावरुणयोर्भागधेयेस्थ विश्वेषाम् देवानाम् भागधेयेस्थ यज्ञे जागृता हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वोर्ध्वमिमध्वरम् पृथिवी देवेषु होत्राय सोमराजन्येह्यवरोहमाभेर्मासं वित्थामा त्वा हि गुंसिषम् प्रजास्त्वमुपावरोहम् प्रजास्त्वामुपावरोहम् सुशृणोत्वर्ग्यः समिधाहवम् मे शृण्वन् त्वापो धिषणाश्च देवीः शृणोतग्रावाणो विदुषो न यज्ञगुम् शृणोति देवः सविताहवम् मे देवीरापोऽपान्नपाद्यमोर्मिहविष्येन्द्रियावान् मलिन्दमस्तम् देवेभ्यो देवत्राधत्त शुक्रगुम् शुक्रमेभ्यो येषाम् भागस्थस्वाहाकार्षिरस्य पापाम् वृद्धगुम् समुद्रस्य मोक्षित्यामुन्नये यमग्ने वृक्षमत्यमामो वाजे मृगञ्जुनाः स यन्ता शश्वतीरिषः। त्वमग्ने रुद्रो असुरो महो दिवस्त्वं शर्धो मारुतम् वृक्षदीशिषे त्वम् वातेररुणेर्याशिषम् गयस्त्वम् घोषाभिधतः पातिमुत्मना आवो राजानमध्वरस्य रुद्रगम् होतारगम् सत्ययजगुम् रोदस्योः अग्न्यम् पुरातनयज्ञो रजित्ताध्यरण्यरूपमवयेर्णुध्वम् अग्निर्होतानिषसादायदीयानुपस्थे मातस्तुरभावुलोके युवागविः पुरुनिष्ठऋतावा धत्ता कृष्णेनामुदमध्य युद्धः साध्येव गर्देववीतिन्नो अद्य जित्वामविदामगुह्याम् सायुरागात्सुरभिर्वसानो भद्रामगर्देवहूतिन्नो अद्य अक्रन्दनग्निस्तनयन्निपद्योः क्षामारेर्हद्वीरुधस्तमञ्जन् सद्यो जज्ञानो विहि विद्धो अख्यदारोदसी भानुना भात्यन्तः देवसो निपुर्वनेकहोदर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सौभगानि पावके तुभ्यन्ताङ्गिरस्तमविश्वाः सुक्षितयः पृथक् अग्ने कामाय ये विरे अश्यामतम् काममग्ने तभोत्यश्यामरयिगुम्रैव सुवीरम् अश्यामवाचमभिवाजयन्तोऽस्यामद्युम्नवजराजरन्ते श्रेष्ठयविष्ठभारताग्नेऽर्जुनन्दमाभर वसो पुरस्पृहम् रयम् पश्विदानस्तन्यतो रोचनस्था अजरेभिर्नानदध्वर्यविष्ठः यः पावकः पुरतमः पुरोणि पृथोऽन्यर्नयादिभर्वन् आयुष्टे विश्वतो दधयमग्निर्वरेण्यः पुनस्ते प्राणाय विपरायक्ष्वगुम् सुवामिरे आयुर्दा अग्ने हविषो विषाणो घृतप्रतीको घृतयो निरेधि घृतम् ते त्वामधुचारुगव्यम् पितेव पुत्रमभिरक्षतादिमम् तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टुतिम् दिवस्परे प्रथमम् जज्ञे अग्निरस्मद्वितीयम् परिजातवेदाः तृतीयमप्सुधमनाजस्रमिन्धानयेनम् जरते स्वाधीः सुजः पावकवन्द्योऽग्ने बृहद्विरोचसे त्वम् घृतेभिराहुतः दृशानो रुक्मपुर्व्याव्यद्योर्दुर्वर्णमायश्रियेरुजानः अग्निरमृतो भवद्वयोभिर्यते नन्द्यौरजनयत्सुरेणाः आयरिषे नृपतिन्ते आनक्षुजयतो निषिद्धन्द्यौरभीके अग्निश्रद्धवनभज्ञं युवानग्न्यस्वाधियम् जनयत्सूदयच्च सते गीयसा मनसा त्वोदभुतशिक्षस्वपत्यस्य शिक्षोः अग्ने राजो नृतमस्य प्रभूतौ भूयावते सुष्टुनयश्चमस्वः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयम् विश्वायश्चर्षणीरभ्यासावाजेषु सासहत् तमग्ने प्रतनासहगुम् रयिगुम् सहस्पराभर त्वगुम् हि सत्योऽद्भुतो दाता वाजस्य गोमतः उक्षान्नाय वशान्नाय सोमपृष्ठाय वेधसे स्तोमैर्विधेमाग्नये पद्माहिषु नो अस्य द्वसद्वा चक्रे अग्निर्जनुषाज्मान्नम् सत्त्वन्नवोर्जसनवोर्जम् धाराजेवजेरवृके क्षेक्षन्दः अग्नायोगुम् शिभवसाधवोर्जमिषञ्चनः आरे माधस्पदुच्छुनाम् अग्ने पवस्वस्वपा अस्मे वर्चः सुवीर्यम् दधत्पोषकम् रयिम् मयि अग्ने पावकरोचिषा मन्द्रया देव जिह्वया आदेवानिवक्षियक्षि च सः पावकजे दिवोऽग्ने देवागुम् निहावः उपयज्ञगुम् हविश्चनः अग्न्यश्रुतिम् वदनमश्रुतर्वे प्रश्रुतिः कविः शुचिरोचन आहुतः उदग्ने शुचिरस्तव शुक्राभ्याजन्तगीरते। तव ज्योतिर्शक्तयः। ॐ आददे ग्रावास्यध्वरगद्देवेभ्यो गम्भीरमिमध्वरम् दध्युत्तमेन बलिरेन्द्राय सोमगुं सुषुतं मधुमन्तम् वयस्पन्तम् वृष्टिवमिन्द्राय त्वा वृत्रघ्न इन्द्राय त्वा वृत्रदुर इन्द्राय त्वाभिमातिघ्न इन्द्राय त्वादित्यवद इन्द्राय त्वा विश्वदेव्यावदे स्वात्रास्थवृत्रदुरो राधो गोर्तामुदस्य पत्नी स्तादेवेर्देवत्रेमं यज्ञम् धत्तोपहूता सोमस्य पिबतोपहूतो युष्माकं सोमः पिबतु यत्ते सोमधिर्ज्योतिर्यत्पृथिव्यां यजुरावन्तरिक्षे तेनास्मै यजमानायोराया कृत्यधिशात्रे वोचोधिरणे वीडू सती वीडये छामोर्ग्यम् छामोर्ग्यम् मे धत्तम् मा वागं हिगं शिरम् माहिकं शिष्टम् रागपागुदकशराक्तास्वादिशाधावन्तम् वनिष्वरा यत्ते सोमादाभ्यन्नामजागृणि तस्मै ते सोम सोमाय स्वाहा। वाचस्पदये पवस्तवाजं वृषा विष्णो अगुंशुभ्याम् कथस्ति पोतो देवो देवानाम् पवित्रमसि येषाम् भागो दिनेभ्यस्त्वा स्वाम् कृतो मधुमते नैषस्कृति विश्वेभ्यस्तेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्पाष्टूर्वन्तरिक्षमन्विः स्वाहा त्वा भवः सूर्याय देवेभ्यस्त्वामरी दिवेभ्य एष तेजोनिः प्राणाय त्वा वयागृहीतोऽस्यन्तर्यच्छमघवन् पाहि सोममुरुष्टराजः समितो यस्मान्तस्ते तथा विद्या वा पृथिवी अन्तर्वन्तरिक्षगं सजोषा देवैरवरे परेष्टान् पर्यामे मघवन् मादयस्वस्मान् कृतोऽसि मधुमतीर्नगिषस्कृति विश्वेभ्यस्त्वेन्द्रियेभ्यो दिव्येभ्यः पार्थिवेभ्यो मनस्त्वाष्टूर्वन्तरिक्षमन्वय स्वाहा भवः सूर्याय देवेभ्यस्त्वामरीचिवेभ्य एष तेजोनिरपानाय त्वा आवायो भूषसुति बाहुवनः सहस्रम् ते नियतो विश्ववार उपोदे अन्धो मध्यमयामि यस्य देवदभिषेपोर्भवेयम् उपयामगृहीतोऽसि वायवे त्वेन्द्रवायू इमे सुताः उपप्रयोभिरागतमिन्दवो वामुशन्तिः उपयामगृहीतोऽसीन्द्रवायुभ्याम् द्वैषदेयोनिः त्वा अयम् वाम् मित्रावरुणा सुतः सोमऋतावृथा ममे विहश्रुतगुंहम् उपयामगृहीतोऽसि मित्रावरुणाभ्याम् द्वैषदेयोनिरृतायुभ्याम् त्वा या भाङ्कशा मधुमत्यस्मिना सूनृतावती तया यज्ञम् विमिक्षतम् उपयामगृहीतोऽस्यश्विभ्याम् वैषदेयोनिर्माद्भीभ्याम् त्वा प्रातर्यशो विमुच्येथामश्विना वेह गच्छतम् अस्य सोमस्य पीतये उपयामगृहीतोऽस्यश्विभ्याम् वैषदेयोनिरश्विभ्याम् त्वा अयम् वेनश्चोदयपृष्टिगर्भा ज्योतिर्जरायोरजसो विमाने इममवागुम् सङ्गमे सूर्यस्य शिशुर्न विप्रामतिभिरिहन्ति उपयामगृहीतो विषण्णाय द्वैषदेयोनिर्भीरताम् पाहि तम् रत्नसा पूर्वसा विश्वक्षेमथा ज्येष्ठतादिम् परिषदगम् सुपर्विदम् प्रतीकीनम् भजनम् दोहसे गिरासञ्जयन्तमनुया सुवर्धसे उपयामगृहीतोऽसि वर्गाय द्वैषदेयोनिः प्रजाः पाहि ये देवा दिव्येकादशस्थपृथिव्यामध्येकादशस्थाप्सुषदोमयिनैकादशस्थते देवा यज्ञमिमञ्जुषद्धोपयामगृहीतोऽस्याग्रयणोऽधिस्वाग्रयणो। जिन्व यज्ञम् जिन्व यज्ञपतिमभिसवना पाहि विष्णुस्त्वाम् पाहि विशन्त्वम् पाहेन्द्रियेणैषयोनिर्विश्वेभ्यस्त्वा देवेभ्यः त्रिपुंशत्रयश्च गणिनो रजन्तो दिवगम् रुद्रा पृथिवीम् च सचन्ते। एकादशासो अप्सुरः सुदगम् सोमम् जुषन्तागम् सवनाय विश्वे उपयामगृहेवास्यायणोऽधिस्वारेणो जिन्वयज्ञम् जिन्वयज्ञपतिमभिसवना पाहि विष्णुस्त्वाम् पातु विशन्त्वम् पाहेन्द्रियेणैषदेयो निर्विश्वेभ्यस्त्वा देवेभ्यः उपयामगृहीतोऽसीन्द्रायत्वा बृहद्वदेवयस्पदमुक्थायिवेयत्त इन्द्र बृहद्वयस्तस्मै त्वा विष्णवे त्वेषेयो निरिन्द्रायत्वोक्थायिवे मूर्धानम् दिवो अरतिम् पृथिव्या वैश्वानरमृताय जातमग्निम् कविगम् सम्राजमतिथिञ्जनानामासन्नापात्रम् जनयन्त देवाः। उपयामगृहीतोऽस्यग्नये त्वा वैश्वानराय ध्रुवोऽसि ध्रुवक्षयध्रुवाणाम् ध्रुवतमोच्युतानामच्युतक्षित्तमजेषदेयोनिरग्नये त्वा वैश्वानराय मधुश्च माधवश्च शुक्रश्च शुचिश्च नभश्च नभस्यश्चेषश्चोर्जश्च नभश्च तहस्यश्च तपश्च तपस्यश्चोपयामगृहीतोऽजितगुं सर्पोऽस्य गुंहस्पत्याय त्वा इन्द्राग्नीमागतगुं सुरङ्गेऽभ्यर्न भोवरेण्यम् अस्य पारन्धिये उपयामगृहीतोऽसीन्द्राग्निभ्याम् वेददेयोनिन्द्राग्निभ्याम् त्वा होमासश्चर्षणे हृतो विश्वे देवास आगता दाश्वागुंसो दाशुषः सुतम्। उपयामगृहीतोऽसि विश्वेभ्यस्त्वा देवेभ्य एषदेयोनिर्विश्वेभ्यस्त्वा देवेभ्यः मरुत्तन्तम् वृषभम् वा वृधानमगवायम् दिव्यगुम् शासमिन्द्रम् विश्वासाहमवसे नूतनायोग्रगुम् सहोदानिगतगुम् हुवेम। उपयामगृहीतोऽसीन्द्राय त्वा मरुत्पदयेष देयो निरिन्द्राय त्वा मरुत्पदे इन्द्रमरुत्त इह यथा अभिवसुतस्य तव प्रणीतीतमशूरसन्मन्नानिवासन्ति कवयस्तु यज्ञाः। उपयामगृहीतोऽसीन्द्राय त्वा मरुत्पदयेष देयो निरिन्द्राय त्वा मरुत्पदे मरुत्वागम् इन्द्रवृषभोरणाय विवासोममनस्पदम् मदाय आदिञ्जस्पजठरे मध्वभोर्म्यन्तगुम् राजासि प्रतिवस्तुतानाम्। उपयामगृहीतोऽसीन्द्राय त्वा मरुत्पदयेष देयो निरिन्द्राय त्वा मरुत्पदे महागुम् इन्द्रोयवोजसा पर्जन्यो वृष्टिमागुम् इव स्तोमैर्वत्सस्य वावृधे। उपयामगृहीतोऽसि महेन्द्राय त्वेष देयो निर्महेन्द्राय त्वा महागुम् इन्द्रो नृपदाचर्षणिप्रावुतद्विबर्हामिनः सहोभिः अस्मद्रियग्वावृधे वीर्यायोरः पृथः उपयामगृहीतोऽसि महेन्द्राय त्वेष देयो निर्महेन्द्राय त्वा कदाचनस्तरीरसिरेन्द्रसस्तसि दासुषे उपवेन्मघवन्भूययन्नु ते दानम् देवस्य पृच्छ्यते। उपयामगृहीतोऽस्यादित्येभ्यस्त्वा कदा जनप्रयच्छस्तुभे निपाधि जन्मनि तुरीयादित्यसवनन्द इन्द्रियमातस्थामृतम् दिवि यज्ञो देवानाम् प्रत्यपि सुम्नमादित्यासो भवतामृडयन्तः आभोर्वाचे सुमतिर्ववृत्त्या गृह्णाश्चेद्यापरिभो वित्तरासत् विवस्वादित्रेषते सोमपीठस्तेन मन्दस्पदेन तृप्यतृप्यास्मदेवयन्तर्पयितारो या दिव्या वृष्ट्यस्तया त्वा श्रीणामि। वाममद्यसवितर्वाममुष्वो दिवे दिवे वामस्मभ्यगुंसावीः। वामस्य हि क्षयस्य देवभूरेरयाभिया वामभाजस्याम उपयामगृहीतोऽसि देवायत्वादमित्रे अदब्धेभिः सवितः पायुभिष्मकम् शिवेभिरद्य परिपाहि नागयम् हिरण्यजह्वस्तु पिता जणव्यसे रक्षामानिर्नाघरकम् सगीषदा उपयामगृहीतोऽसि देवायत्वादमित्रे हिरण्यपाणिभूतये सविता रघुमह्वये सचेत्ता देवतापदम् उपयामगृहीतोऽसि देवायत्वादमित्रे सुशर्मादिप्रतिष्ठाना बृहदक्षेण महेशेभ्यस्त्वादेवेभ्यः बृहस्पतिसुदस्य इन्दो पत्रे बन्धम् ग्रहम् गृह्णाम्यग्ना सोमम् पिबस्वाहा हरिरतिहार्यो जनो हर्यो स्थातावज्रस्य भर्ता कृष्णेन प्रेतावस्य ते देव सोमेष्टयजुषस्तुतस्तोमस्य सस्तोक्षस्य हरिवन्तम् गृहम् गृह्णामि हरेस्थ हर्योर्धानाः सह सोमा इन्द्राय स्वाहा अग्रायोगुं शिववसा सुवार्जमिषञ्चनः आरे माधस्वदुच्छुना उपयामगृहीतोऽस्यग्नये त्वा तेजस्पदयेष तेजोनिरग्नये त्वा तेजस्पदे उत्तिष्ठन्नोजसा सह पीत्वा क्षिप्रे अवेपयः सोममिन्द्रचमो सुतम् उपयामगृहीतोऽसीन्द्रायत्तौजस्पदयेष तेजोनिरिन्द्रायत्तौजस्पदे तरणिर्विश्वदर्शदार्ज्योतिष्कृतसि सूर्या विश्वमाभासिरोचनम् उपयामगृहीतोऽसि सूर्यायत्वाभ्राजस्पदयेष सूर्यायत्वाभ्राजस्पदे आप्यायस्वमनिन्दमसोमविश्वाभिरोतिभिः भवानः प्रथस्तमः ईयुष्टे पूर्वतरामवस्यम् दीक्षन्ते मुषतम् मर्त्यासः अस्माभिरो न प्रतिचक्ष्या भूतो तेयन्दिये अपरेषु पश्यान् ज्योतिष्मतेन् त्वा साधयामि ज्योतिष्कृतम् त्वा साधयामि ज्योतिर्विदम् त्वा साधयामि भास्वतेन् त्वा साधयामि ज्वलन्तेन् त्वा साधयामि मल्मलाभवन्तेन् त्वा साधयामि दीप्यमानान् त्वा साधयामि रोचमानान् त्वा साधयाम्यजस्रान् त्वा साधयामि बृहज्ज्योतिषम् त्वा साधयामि बोधयन्तेन् त्वा साधयामि जाग्रतेन् त्वा साधयामि प्रयासाय स्वाहा यासाय स्वाहा वियासाय स्वाहा संयासाय स्वाहा यासाय स्वाहा वयासाय स्वाहा शुचे स्वाहा शोकाय स्वाहा तप्यत्वये स्वाहा तपते स्वाहा ब्रह्महत्यायै स्वाहा सर्वस्मै स्वाहा चित्तकम् सन्तानेन भवै यज्ञारुद्रम् नाम शमयज्ञस्थूलहृदयेनाग्निम् हृदयेन रुद्रम् लोहितेन सर्वम् मदस्नाभ्याम् महादेवमन्तः पार्श्वेनौषिष्ठकनकम् शृङ्गेन गोश्याभ्याम् आतिष्ठवृत्रहन्तयुक्ता ते ब्रह्मणा हरे अर्वाचीनकम् सुदेवनो ग्रावाकृणोतु भग्नुना उपयामगृहीतोऽसीन्द्रायत्वा षोडशिन षोडशिने इन्द्रनिर्धरे महतो प्रतिष्ठशवशमषीणाम् च स्तुतिरुपयज्ञम् च मानुषाणाम् उपयामगृहीतोऽसीन्द्रायत्वा षोडशिन येन्द्रायत्वा षोडशिने असामि सोम इन्द्रते सविष्ठशिष्टवागहि आत्वा प्रणक्तिन्द्रियमुणजस्सूर्यन्नरश्मिभिः उपयामगृहीतोऽसीन्द्रायत्वा षोडशिने षोडशिने सर्वस्य प्रतिशीवरे भूमिस्तोपस्ताधिता शोणास्मै सुषदा भवयच्छास्मै शर्म सप्रथाः उपयामगृहीतोऽसीन्द्रायत्वा षोडशिन षोडशिने महागम् इन्द्रो वज्रबाहुः षोडशी शर्म यच्छतु। स्वस्ति नो मघवा करोतु हन्तु पाप्मानयोऽस्मान् द्वेष्टि वयामृहीतोऽवीन्द्राय त्वा षोडशिन एषेयोरिन्द्राय त्वा षोडशिने सजोषा इन्द्रसगनो मरुभ्यः सोमम् पिबवृत्रहन् शूरविद्वान् जगिशत्रोगम्रमृथो नदस्वाधाभयम् कृणुहि विश्वतो नः उपयामृहीतोऽसीन्द्राय त्वा षोडशिन एषेयोरिन्द्राय त्वा षोडशिने उदित्यम् जातवेदसम् देवम् वहन्ति केतवः ऋषे विश्वाय सूर्यम् चित्रम् देवानामुदगादनीकम् चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षकम् सूर्य आत्मा जगतस्तुषश्च अग्नेमय सुपथाराये अस्मानि विश्वानि देव वैनानि विद्वान् योऽध्यस्मद्युहुराणमेनो भूयिष्ठान् तेन मुक्तिम् विधेम इमम् गच्छ सुवः पदरूपेण वो रूपमभ्यैविमयसा वयः तुथो वो विश्ववेदाभिभजतु परिशिष्ठे अधिनाके एतत्ते अग्नेनाधरैति सोमच्युतन्दन्मित्रस्य पथानयर्तस्य पथा प्रेतचन्द्रदक्षिणा यज्ञस्य पथा विगालयन्ते ब्राह्मणमध्यलाभ्यातपृथिवारेयम् पितृमन्तम् पैतृमत्यगम् सुधातु दक्षिणम् विश्वभस्यभ्यन्तरिक्षम् यदस्मदस्यैरस्मद्दादेवत्रा गच्छतु मधुमये प्रदातारमाविशदानवहायास्मान् देवया पथेत सुकृता लोके सीदतन्नः सद्यस्कृतम् धाताराजस्य पितेदञ्जुषन्ताम् प्रजापतिर्निधिपतिर्नो अग्निः त्वष्टा विष्णुः प्रजयासगम् रदानो यजमानाय द्रविणम् दधातु समीन्द्रणो मनसाने विगोभिस्तकम् सोरिभिर्मघवान् सर्गस्वस्त्या सम्ब्रह्मणा देवकृतम् यदस्ति सन्देवानागुम् सुमत्या यज्ञयानाम् संवर्चसा पयसा सन्तनोभिरगन्महि मनसा सगुम् शिवेन त्वष्टा नो अत्र परिवः कृणोत्तनुमाष्टु तनुवो यद्विनिष्टम् यदद्यत्वा प्रयति यज्ञे अस्मिन्नग्ने होतारमवृणीमहीह ऋधगया ऋधगुता समिष्ठा प्रजाननयज्ञमुपयाहि विद्वान् स्वगावो देवाः सदनमकर्मया जग्मसवने चञ्जुषाणाः दक्षिवागुंसः पविवागुंसश्च विश्वेऽस्मे धत्तवसवो वसूनि यानावहवशतो देवदेवान् तान् प्रेरयस्वे अग्ने सधस्थे वहमाना भरमाना हवेगुं शिवसं धर्मम् दिवमातिष्ठतानो यज्ञयज्ञम् गच्छ यज्ञपतिम् गच्छ स्वां योनिम् गच्छ स्वाहैषते यज्ञो यज्ञपते सहसोक्तवाकः सुवीरः स्वाहा देवा गातुमितो गातुम् वित्त्वा गातुमिदमनधस्पत इमम् नो देवदेवेषु यज्ञज्ञ स्वाहा वाजस्वाहा वातेधाः उरुगुंहि राजा वरुणश्चकार सूर्याय पन्थामन्वेतवाहु अपदेपादाप्रतिहारवेकरुतापभक्ताहृदयापिधश्चित् शरन्ते राजन् भिडजः सहस्रमुर्वीकम् भीरासुमधिष्ठे अस्तु बाधस्मद्वेषो निर्वृतिम् पराजे कृतम् चितेन प्रमुध्यस्मत् अभिष्ठितो वरुणस्य पाशोऽग्नेरनीकमपाविवेश अवान्नवाप्रतिरक्षन्न सूर्यन्तमे दमे समिधै यक्ष्यग्ने जिह्वाघृतमुच्चरण्येत्समुद्रे ते हृदयमप्सन्तः सन्त्वाविसन्तोषधीरुतापो यज्ञस्य त्वा यज्ञपते हविर्भिः सोक्तवाके नमो वाके विधेमावपृथनिचम् गुणनिचेरुसुनिचम् गुणावदेवैर्देवकृतमेनो यादमर्त्यैर्मर्त्यकृतमुरोराणो देवऋषस्पाहि सुमित्राण आपवोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् वेद्यम् च वयम् दृष्ट्वो देवीरापयेष वो गर्भस्तम्भः सुप्रीतगुम् सुभृतमगन्म देवेषुणः सुकृतो प्रतितो वरुणस्य पाशः प्रत्यस्तो वरुणस्य पाशयेधोऽस्येधिषीमहि। हि समिदसि तेजोऽसि तेजो मयिधेत्यपो अन्वचारिषकुम् रसेन समसृक्ष्महि। पयस्वागुम् अग्न आगमन्तम् मासगुम् सृजवर्चसा। यस्त्वा हृदा गिरिनामन्यमानो मर्त्यम् मर्त्यो जोहवीमि। जातवेदो यशो अस्मासु धेहि प्रजाभिरग्ने अमृतत्वमस्याम्। यस्मै त्वम् सुकृते जातवेदमुलोकमग्ने गृणवस्योनम्। अश्विनकम् सपुत्रिणम् वीरवन्तम् गोमन्तकम् रयिन्नशते स्वस्ति। त्वे सुपुत्रशवसो वृत्रम् कामकादयः न त्वामिन्द्रातिरिच्यते। उक्थमुक्थे सोम इन्द्रम् ममादनीथे नीथे मघवानकम् सुतासः। यदीकम् सबाधः पितरम् न पुत्राः समानरक्षा अवसे हवन्ते। अग्ने रसेन तेजसा जातवेदो विरोचसे। रक्षोहामीव चातनः अपो अन्वचारिषकुम् रसेन समसृक्ष्महि। पयस्वागुम् अग्नागमन्तम् मासगुम् सृजवर्चसा। वसुपतिर्हिगमस्यग्ने विभावसुः श्यामते सुमतावपि। त्वामग्ने वसुपतिम् वसूनामभिप्रमन्ते हृदयेषु राजन्। त्वया वाजम् वाजयन्तो जयेमाभिष्यामवत्सृतेर्मर्त्यानाम्। त्वामग्ने वाजसातमम् विप्रावर्धन्ति सुष्ठुतम् स नो रास्वसुवीर्यम्। अयम् नो अग्निर्वरिवः कृणोद्वयम् वृथः पुरयेतु प्रभिन्दन्। अयगुम् शत्रून् जयतु जर्हृषाणोऽयम् वाजम् जयतु वाजसातौ। अग्निनाग्निः समिध्यते हविर्गृहपतिर्युवा हव्यवाद्युष्वास्यः। त्वग्निह्यग्ने अग्निना विप्रो विप्रेण सदा सखा सख्या समिध्यते। उदग्ने सुजयस्तव ज्योतिषा। ॐ देवासुराः संयत्ता आसन्ते देवा विजयमुपयन्तोऽग्नौ वामम् वसु संयदधते नमुना भविष्यति यदि नो जेष्यन्ति अन्यकामयतेनापाक्रामत्तद्देवा विजित्या वरुणोत्समाना अन्वायन्तनस्य सहसादित्सन्दसोरोधेत्यदरोधेत्तद्रुद्रस्य रुद्रत्वं यदश्वशीयतत्र जतगुं हिरण्यमभवत्तस्मात् जतगुं हिरण्यमदक्षिण्यमसृजगुं हि यो बर्हिषि ददाति पुरास्य संवत्सरात् गृहे रुदन्ति तस्मात् बर्हिषि स्वाग्निरब्रवीत् भाग्यसान्यथवगिदमिति पुनराधेयन्ते केवलमित्यब्रुवन् वृद्धवत् खलु स इत्यब्रवीद्यो मद्देवत्यमग्निमादधाता इति तं पूषाधत्ततेन पूषाध्नात् तस्मात् पौष्णाः पशव उच्यन्ते तं त्वष्टाधत्ततेन त्वष्टाध्नात् तस्मात् त्वाष्टाः पशव उच्यन्ते तं मनुराधत्ततेन मनुराध्नात् तस्मात् मानव्यः प्रजा उच्यन्ते तं धाता धत्ततेन धातार्ध्नात् संवत्सरो वै धाता तस्मात् संवत्सरम् प्रजाः पशवो न प्रजायन्ते य एवम् पुनराधेयस्यर्धिम् वेदर्ध्नोत्येव योऽस्यैवम् बन्धुताम् वेद बन्धुमान् भवति भागधेयम् वा अग्निराहित इच्छमानः प्रजाम् पशो निजमानस्योपदोद्रावोद्वास्य पुनरादधीत भागधेयेनैवैनगुम् समर्थयत्यथो शान्तिरेवास्यैषा पुनर्वस्वोरादधीतैतद्वै पुनराधेयस्य नक्षत्रं यत्पुनर्वसो स्वायामेवैनं देवतायामाधाय ब्रह्मवर्चसी भवति दर्भैरादधात्ययादयामत्वाय दर्भैरादधात्यभ्य एवैनमोषधीभ्यो मरुद्ध्याधत्ते पञ्चकपालः पुरोडासो भवति पञ्चवार्षवरुद्ध्य एवैनमरुद्ध्याधत्ते।